सरस्वती मावाहयामि ओं भूर्भुवस्वः यज्ञोपवीते गायत्री सावित्री सरस्वती मावाहयामि जोक्ष सूर्यं विषे यमुददान् महतोर्नवात् विभ्राजमानस्थलिर्षभो लोहिताक्षः सूर्यो विपश्यन् मनसा पुनातो सूर्युనికి చూపియండి ఒకసారి యజ్ఞోపవీతం దర్శయిత్వా ఒకసారి ఆ యజ్ఞోపవీతాన్ని చూసి నమస్కారం చేయండి అందరు భక్తులు राजा रामचंद्र भगवान की जय। यज्ञोपवीतं परमं पवित्रं प्रजापते यत् सहजं पुरस्तात् आयुष्यम् अग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीत धारण मुहूर्त सुमुहूर्तस्तु सुमुहूर्त काले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत आनुकूल्यतः फलसिद्धिरस्तु। अधुपर्केण